नाना पुराण नागेश्वर गोत्रोत्पन्नः प्रेमानंद नामविष्णुः भगवती सर्वमंगला देवी आश्रित समस्त भक्त वृंदानां सर्वेषां जनानां एतत् आयु आरोग्यः समस्तः भगवत श्री श्री सूर्यनारायणाय कृपा प्रसाद सिद्ध्यर्थं एततः करिष्यमाणः पंचदिवसव्यापी भगवती सर्वमंगला देवी कृपा प्रसाद सिद्ध्यर्थो तथा सत्य अनुसारेण यथाविधोपचार द्रव्ये पूजन क्रमारंभ क्रियते सदा जगच्चक्षु नमस्तुते सूक्ष्ममायुष्यतारोग्यं नमदेवक्षमेवतः पद्माकरपद्मासन पद्मगर्भसमद्युतिः सपदा सर्वसंयुक्तैकराजो नमः। ओम नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूति सहस्रभानवे विश्वामरजातवेदसे त्वमेव चर्घ्यं प्रतिगुह्नदेवदेवाय नमो नमः। ओम भूर्सूर्यादित्याय प्रकाश शक्ति सहिताय विश्वानेव सिन्धुं दुरितातग्निः लोकाम् अग्निवर्णां तपसा ज्वलन्ति वैरोचनी कर्म फले दुष्टा दुर्गा देवी शरणं अहं प्रपद्ये सुतरसितरसे नमः। उदे ब्रह्मणे नमः, उदे अनन्ताय नमः। मध्ये ओम श्री अंबिकायै भगवती सर्वमंगलादेवी नमो नमः। ओम ह्रीं आधार शक्तये नमः, ओम आय नमः, ओम आय नमः, ओम कालाग्निरुद्राय नमः, ओम श्वेतदीपाय नमः, ओम रत्नोज्ज्वलसहित सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमः। जादेवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमस्तस्यै। गगनं चक्षुमित्रस्य अप्रत्यावापुरुषिचन्द्रविष्णुसूर्यरात्मा जगतस्तसुषष्ठः। ओम चित्रं देवानां मूलविग्रहं चक्षुमित्रस्य वरुणस्याग्ने अप्रत्यावापृथिवीचान्तरिक्षं सूर्यरात्मा जगतस्तसुषष्ठः। ओम तच्चक्षुरेव हितं पुरस्तातः शुक्रः उचरे पश्येमः सर्वसतं जिवेम सर्वदः शतं सूर्याम सर्वदशतं पद्मनाम सर्वदशतं मदिनाम सर्वदशतम् इति चक्षुप्रदानो। विश्वदेवा सूर्यपर्यन्तां सुप्रतिष्ठितो भव। ओम अस्य प्राण प्रतिष्ठन्तु अस्य प्राण क्षरन्तु च अस्य देवत्वमर्चाय मां हेतिष्ठतश्चनः। ओम यस्ते प्राणवसुसुप्रविष्टदेवानाम् आविष्टमुनैर्मुखस्ते आत्मनावं संभूतवानाय भूयो सदिद्योगन्धार्य सुमनोहरः आग्रह सर्वदेवानां धूपयो प्रतिगृह्यता। ओम गन्धगोलकर्पूरं दसागं वनस्पति ददामि तव प्रीत्यर्थं गृह्यतां परमेश्वरी। देवीं शिरं पातु ललाटौ शूलधारिणी चक्षुषे खेचरी पातु कर्णे च वरवाहिनी जिह्वा मे चंडिका पातु ग्रीवायं पातु कालिका नासं कपालिनी पातु स्वदेहे चक्रधारिणी हृदयं ललिता देवीं उदरं सिंहवाहिनी गुहं भगवती दुर्गा द्वाभिरुवरवाहिनी महाकाली तु जंघांसे द्रौपदे शूलधारिणी एवं सुत्तासि देवी तु त्रैलोक्य रक्षकारिणी रक्ष मे सर्वगोत्राणि दुर्गा देवी नमस्तुते। ॐ भूर्भुवस्वः अंबिकायै नमः। ॐ भूर्भुवस्वः दुर्गायै नमः। ॐ भूर्भुवस्वः दुर्गतिनाशिन्यै नमः। ॐ भूर्भुवस्वः दुर्गतशमन्यै नमः। ॐ भूर्भुवस्वः चण्डिकायै नमः। ॐ भूर्भुवस्वः चण्डमुण्डधारिण्यै नमः। ॐ भूर्भुवस्वः नवदुर्गायै नमः। ॐ भूर्भुवस्वः कालरात्र्यै नमः। ॐ उठ रहे तो गायत्री भटो देव नमस्ते। ओम श्रीं ह्रीं क्लीं बम बटुकाय नमः। ओम श्रीं ह्रीं क्लीं बम बटुकाय नमः। ओम श्रीं ह्रीं क्लीं बम बटुकाय नमः। ॐ भूर्भुवस्वः दैरिव भुम्ना पृथिवीं वरिण्णा तस्यास्ते पृथिवी देव यजने पुष्पेऽग्निमन्नादमन्नादयादधते। ॐ उत्बुधस्वाग्ने प्रतिजागृहि त्वामिष्टपूर्ते संसृजथागमयं च अस्मिन् सद्भ्यस्ते अभ्युतरस्मिन् विश्वदेवा जजमानश्च सीदत। धानं सर्वाभरणभूषितं शीतपद्मासनं सन्तं मेषारूढं सुरत्तमं चतुःसृत्वविनाशं च षड्लोचनं विराजितं सप्तहस्तं चतुर्शृङ्गं सप्तजिह्वां विशीर्षकं प्रसन्नमणिसन्ध्यायित सर्वकर्मार्थसिद्धिदम्। ॐ भूर्भुवस्व अहं सत्यनामाग्रहे तदासनं नमः पादासनं नमः पादयो पाद्यं नमः हस्ते ऊर्ध्वं स्वाहा। ॐ रं वैश्वानर जातवेदो इहावोलिताख्य सर्वकर्माणि साधय स्वाहा। इदं अग्नये इदं नाम। ॐ अग्नये गर्भाधानकर्म सम्पादयामि स्वाहा। इदं अग्नये इदं नाम। ॐ अग्नये पुंसवनकर्म सम्पादयामि स्वाहा। इदं अग्नये इदं नाम। ॐ अग्नये शिवन्तमयन कर्म सम्पादयामि स्वाहा। इदं अग्नये इदं नाम। ॐ अग्नये जातकर्म सम्पादयामि स्वाहा। इदं अग्नये इदं नाम। ॐ अग्नये नामकरण सम्पादयामि स्वाहा। इदं अग्नये इदं नाम। ॐ अग्नये ह्रीं क्लीं चामुण्डा विच्चे भगवती सर्वमंगलादेवी स्वाहा। इदं सर्वमंगलादेवी इदं नाम। ॐ ऐं ह्रीं क्लीं चामुण्डा विच्चे भगवती सर्वमंगलादेवी स्वाहा। इदं सर्वमंगलादेवी इदं नाम। ॐ ऐं ह्रीं क्लीं चामुण्डा विच्चे भगवती सर्वमंगलादेवी स्वाहा। इदं सर्वमंगलादेवी इदं नाम। ॐ महादेवी विद्महे कन्याकुमारी धीमहि तन्नो देवी प्रचोदयात् स्वाहा। इदं दुर्गायै इदं नाम। ॐ ऐं ह्रीं क्लीं चामुण्डा विचे दुर्गायै स्वाहा। इदं दुर्गायै इदं नाम। ॐ गिरिजाय विद्महे ओम गिरिजाय विद्महे शिवपत्ने धीमहि तन्नो देवी प्रचोदयात् इदं पार्वत्यै इदं नाम। ओम भूर्भुवस्वः कान्तार्तिकेयाय स्वाहा। इदं कुमारस्वामिने इदं नाम। हे सुख दुख निवारिणी हे सर्वमंगलकारिणी हे चंड मुंड विदारिणी तू सुमनि तुम्ब संहारिणी हे महिषादानव मर्दिनी काली हे तू ही कपालिनी तू ही मातु सृष्टि सजन करे तू ही दानवो का दलन करे। दुर्गा तू ही लक्ष्मी तू ही सरस्वती का स्वरूप है कण कण में तू ही समाई है तू ही छाम है तू ही धूप है। हे चिंतापूर्णि नमस्तुते।